नमस्ते मित्राणि संभाषण संस्कृतं वार्तावाहिनी संस्कृतकार्यक्रमाय स्वागतं सुस्वागतं। मित्राणि अद्य मित्रदिनोत्सवः अस्ति इति कारणेन वयं तत्र तावत् संस्कृतभाषायां कीदृशाः श्लोकाः सन्ति, कीदृशाः तत्र तावत् सन्देशाः, आदेशाः, उपदेशाः, मार्गदर्शनानि च सन्ति इति विषये सम्यक्तया ज्ञातुं प्रयत्नं कुर्याम। मित्राणि वयं जानीमः एव संस्कृतभाषायामेव श्लोकाः भवन्ति। विश्वे अन्यासु भाषासु श्लोकाः न भवन्ति। छन्दोमयरूपेण, सङ्गीतमयरूपेण, साहित्यमयरूपेण, सन्देशात्मक, उपदेशात्मक एवमेव आदेशात्मक तत्र मार्गदर्शनात्मक श्लोकाः अगणीयाः श्लोकाः तत्र संस्कृतभाषायां वर्तन्ते एव। तेषु सर्वेषु अपि श्लोकेषु उत्तमसन्देशाः भवन्ति, आदेशाः, उपदेशाः, मार्गदर्शनानि च भवन्ति। अद्य वयं मित्रदिनम् अस्ति इति कारणेन श्लोकेषु मित्रस्य लक्षणं किं भवितुमर्हति, कीदृशरूपेण वयं मित्राणि सहस्राधिकमित्राणि प्राप्तुं शक्नुयामः इति विषये तत्र तावत् उत्तम मार्गदर्शनानि सन्ति। अतः मित्राणि अस्माकं जीवने सर्वदापि मित्राणि वयं प्राप्नुयामः, न तु शत्रवः। मित्राणि सर्वाणि अपि कदापि शत्रवः न भवेयुः एव, शत्रवः अपि मित्राणि भवेयुः। तादृश तत्र व्यवहारज्ञानम् अत्यन्तम् आवश्यकं भवति। व्यवहारेण एव मित्राणि शत्रवः च भवन्ति इति वयं सर्वेपि जानीमः एव। अतः अद्य वयं मित्रसम्पादनं, मित्र आर्जनं, अधिकानि मित्राणि प्राप्तुं वयं किं कर्तुं शक्नुयामः, तत्र कीदृशाः उपायाः वर्तन्ते इति विषये तत्र संस्कृतभाषायाम् एकः श्लोकः वर्तते। तं श्लोकं पठित्वा तस्य व्याख्यानम् अहं तत्र कृत्वा व्याख्यानं करोमि। मित्राणि इदानीं पश्यन्तु। श्लोकः अयं वर्तते यत् ददाति प्रतिगृह्णाति गुह्यमाख्याति पृच्छति भुङ्क्ते भोजेते चैव षड्विधं मित्रलक्षणं। ददाति पूर्वैकवारं श्लोकं पठामि। श्लोकं वयं सावधानचित्तेन श्रोतुं प्रयत्नं कुर्याम। श्लोकं यदि सम्भवति कण्ठस्थमपि कुर्मः, लिखित्वा कण्ठस्थमपि कुर्मः। श्लोकः अयं वर्तते यत् ददाति प्रतिगृह्णाति गुह्यमाख्याति पृच्छति भुङ्क्ते भोजेते चैव षड्विधं मित्रलक्षणम् इति श्लोकः अस्ति। अनुष्ठुप् छन्दसि श्लोकः अस्ति। इदानीम् एतस्य श्लोकस्य प्रतिपदार्थं ज्ञातुं प्रयत्नं कुर्याम। मित्राणि ददाति गिविङ्ग् इत्युक्ते दानं करोति। एवमेव प्रतिगृह्णाति एक्सेप्टिंग इत्युक्ते अंगीकरोति। गुह्यं सीक्रेट इत्युक्ते रहस्यम् आख्याति टेल्लिंग इत्युक्ते वदति। पृच्छति आस्किंग पुनः किं प्रच्छनं करोति। पृच्छति इत्युक्ते ज्ञातुम् इच्छति इत्यर्थः। एवमेव भुङ्क्ते ईटिंग खादति, भोजयते फीडिंग खादयति च। एवमेव च अपि च एवं किं वदामः च एंड एव सर्टन्ली षड्विधं 6 वेस्, षड् विधाः तत्र प्रीतिलक्षणं, फीचर्स् आफ् लव्, फीचर्स् आफ् फ्रेंडशिप अपि इत्युक्ते अस्माकं प्रीतेः प्रदर्शनं कर्तुं षड् उपायाः अत्यन्त आवश्यकाः भवन्ति। इत्युक्ते अस्माकं मित्रं भवेत् इत्युक्ते एतादृश किं चिन्तनानि अत्यन्त आवश्यकानि भवन्ति। अत्र पूर्वैकवारम् अहं श्लोकस्य भावं तत्र तावत् प्रतिपदार्थं पठामि। वयं सावधानचित्तेन शृणुयाम। ददाति गिविङ्ग् प्रतिगृह्णाति एक्सेप्टिंग गुह्यं सीक्रेट आख्याति टेल्लिंग पृच्छति आस्किंग भुङ्क्ते ईटिंग भोजयते फीडिंग च एंड एव सर्टन्ली षड्विधं 6 वेस् प्रीतिलक्षणं फीचर्स् आफ् लव्। मित्राणि इदानीम् एतस्य भावम् अहं संस्कृतेन किञ्चित् भावं पठित्वा श्रावयामि। भावं तस्य वक्तुम् अहं प्रयत्नं करोमि। किं वदति यत्र संस्कृतभावार्थः एवं वर्तते यत् यच्छति स्वीकरोति, रहस्यं वदति, रहस्यं पृच्छति, भोज्यं भुङ्क्ते भोज्यं भोजयते च इति प्रीतिलक्षणं षड्विधम् अस्ति इत्यर्थः। स्नेहः अस्ति इति कथनेन न भवति।
तत्र तद्भावप्रकटनेन एव भवति। तत्र दानं स्वीकरणं खादति खादयति वदति शृणोति एवं सर्वविधाः स्वाभाविकाः व्यवहाराः भवन्ति। प्रतीक्षो अपरिभावः न भवति। स्वाभाविकः अकृत्रिमः व्यवहारः एव मित्रत्वे भवति। इदानीं वयं हिंदी भाषायाम् एतस्य भावं पश्येम। देना स्वीकार करना, अपने रहस्यों को बताना और दूसरे से सुनना, भोजन करना और कराना, ये प्रेम के 6 लक्षण हैं। सबके मन में प्रेम होते हुए भी ज्यादातर लोग उनके प्रकट करना नहीं जानते। आजकल यह कमी खूब दिखाई दे रही है। घर में माता पिता और बच्चों के बीच में भी प्रेम को प्रकट करते हुए कम दिखाई देते हैं। प्रेम देने से ही बढ़ता है, इसलिए सुभाषित में पहले देने को कहा होगा। देना और लेना, आपस में रहस्यों को बांटना, साथ में बैठकर भोजन करना और कराना, ये सब प्रेम को प्रकट करने के तरीके होते हैं। कुछ लोग तो देते हैं पर स्वीकार करने से हिचकिता हैं। अन्यों के रहस्यों को सुनने में उत्सुक होंगे पर अपनी बातों को छुपाएंगे। इस प्रकार एक तरफ होने से प्रेम की वृद्धि नहीं होगी। संभावना से ही प्रेम की पुष्टि होती है। स्नेह का प्रकटीकरण और पुष्टिकरण कैसे करना है, यह सुभाषित याद दिलाता है। यह सुभाषित ठीक तरह से याद दिलाता है। मित्राणि, इदानीम् एतस्य भावं वयम् आङ्ग्लभाषया वयं ज्ञातुं प्रयत्नं कुर्याम। आङ्ग्लभावार्थः एवं वर्तते: गिविंग एंड टेकिंग, exchanging secrets, eating together and giving food are 6 features of love. Though everyone loves someone, seldom does a person show them, which is a significant drawback of today's world. We can observe this shortage even between parents and their children. Mitrani, giving is more important than taking. We must give more in return whatever we take. Similarly, one might show great interest in listening to other people's secrets but not sharing their affairs. Such one-sided dealings are not suitable to maintain healthy relations. To nurture and strengthen love, all the people involved should actively and carefully take care of the relations and maintain equality in their conduct. मित्राणि, अस्य श्लोकस्य किं वदामः भावः। इदानीं पौरेकवारम् अहं श्लोकं पठित्वा श्रावयामि। सावधानचित्तेन श्लोकं वयं किं वदामः श्रोतुं प्रयत्नं कुर्याम। ददाति प्रतिगृह्णाति गुह्यमाख्याति पृच्छति भुङ्क्ते भोजयते चैव षड्विधं मित्रलक्षणम्। अत्र अष्ट आहत्य 32 अक्षराणि वर्तन्ते। अतः एतानि सर्वाण्यपि अक्षराणि, पदानि, वाक्यानि यानि वर्तन्ते खलु, वयं कण्ठस्थं कृत्वा बुद्धौ निक्षिपेम। संस्कृतभाषायाः विकासः भवेत् इत्युक्ते सर्वविधाः अपि जनाः सहस्राधिकश्लोकान् कण्ठस्थं कुर्युः। नवीनानि नूतनवाक्यानि अपि, नित्यदिन व्यावहारिकवाक्यानि अपि सम्यक्तया कण्ठस्थं कृत्वा पठित्वा ज्ञात्वा नित्यजीवने संस्कृतं तत्र सर्वैः अपि मानवैः तत्र आनेतव्यं भवति इति उक्त्वा अहं मम वाणीतः विरामं स्वीकरोमि। पूर्वमेकवारं मित्रदिनोत्सव शुभाशयान् सर्वान् अपि अहं प्रकटयामि। सर्वेभ्यः जनेभ्यः अपि अहं प्रकटयामि, निवेदयामि, सर्वान् प्रकटयामि इति उक्त्वा विरमामि। धन्यवादः। नमस्ते।